भगवते साधनाय नमः सप्तादि शिवरामानंदविषय सुमित्रानंदविषय रोमनाथनंदविषय विचिदानंदविषय इंगे वीटंडी गोविंदाय नमः विष्णुवे नमः मंत्रपुष्पं यो वामस्वं वेदप्रजवान् प्रजवान् पदवान् भवति आयधनवाहन् भवति ఆపత్బంధం ఇలాంటి కూడా బ్రహ్మాండ సంగీ చక్రాల శ్రీమన్నారాయణ వేణుగోపాల నీకు ఉపయోగారు భవిష్యత్తు కోసం ఉపయోగారు నువ్వు దర్శనం బాగా ఏడాదిగా కష్టం గురువు కష్టం ఐశ్వర్యం తన దాన్ని సర్వదలు కూర్చొని నారాయణ కృష్ణ विश्वरंभवं विश्वं नारायणं देवमच्चरं परमं भदं विश्वदपरमानित्यं विश्वं नारायणगं भजे विश्वमेवेदं पुरुषं तत्तिष्ठमुपदेवते पदें विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणमगादि विश्वात्मानं नारायणं नारायण परब्रह्म दत्तं नारायण परः यच्च हिन्दति जगच्चरं दृढद्वा अन्तर्भवं व्याप्य नारायण स्थितः अनन्तमं कविं समुद्रेण विश्वरंभवं पद्मकोशप्रजां हृदयं व्याप्यतोमुखम् अनोष्टदस्यान्ते नाभ्यं परितिष्ठते ज्वालमाला विलम्बादे विश्वस्यागतनमगद सन्दर्भुजनापुस्तलम्पत्य कोशजन्यवं तस्यान्तर्जे रघुं तस्मिन् सर्वविष्टितं तस्य मध्ये महालग्ने ज्वालविभञ्जन्तिष्ठ नाहारं तिलकविः गृहभूतमतसा यस्मै सन्ददा वैद्यसुन्देह मावाधनमस्तदः नीलदवयदमत्यस्तद उल्लेखयोपास्वराः नीबालसुखमद्दनि पिता बासोजनमम शाब्रह्मस्य शिवचरिषेन्द्रहोदर परमेश्वरान् तदगं सत्यं पुरुषं कृष्णमङ्गलं भूतरूपाक्ष वै नमो नमः श्रीमन्नारायणात्मके वासुदेवाय तन्नो विष्णु प्रचोदयात् महादेवी सत्मके विष्णुमत्स्यं तन्नो विष्णु प्रचोदयात् ओम हरि ओम दामोदरत्मके जाणिके वल्लभाय तन्नो कृष्ण प्रचोदयात् हरि ओम